सर्वेभ्यः शुभसायंकालः। एषः युवकः अस्ति। एषः युवकः अस्ति। एषः बालकः आसीत्। एषः बालकः आसीत्। एषा गृहिणी अस्ति। एषा गृहिणी अस्ति। एषा बालिका आसीत्। अद्य मंगलवासरः अस्ति। ह्यः सोमवासरः आसीत्। अद्य 20 दिनाङ्कः अस्ति। ह्यः 19 दिनाङ्कः आसीत्। किम् एतत् स्पष्टमस्ति वा? युवकः प्रातः 10 वादने विद्यालये आसीत्। पिता प्रातः 11 वादने कार्यालये आसीत्। कः कुत्र आसीत्? कृपया वदतु। अहं प्रातः काले छात्रः, पिता, गृहिणी। मम माता प्रातः काले 7 वादने मंदिरे आसीत्। बहु समीचीनं महोदय। मम प्रातः 5 वादने विश्रामे आसीत्। मुख्यमंत्री गतमासे देहली नगरे आसीत्। शिक्षिका 8 वादने विद्यालये आसीत्। बहु समीचीनं भगिनी महोदय। योगेशः 8 1 शिक्षकः आसीत्। कृपया। साधु प्रातः काले भिक्षाम् आश्रमे आसीत्। किं स्पष्टमस्ति वा? बालकः 10 वादने विद्यालये आसीत्। बालकाः 10 वादने विद्यालये आसन्। छात्रः वर्गे आसीत्। छात्राः वर्गे आसन्। सेवकः 7 वादने गृहे आसीत्। सेवकाः 7 वादने गृहे आसन्। किं स्पष्टमस्ति वा? कृपया एकमेकं वाक्यं वदतु। सेवकः, गुरुः, माला, गीता, सैनिकः। कृपया कोऽपि शब्दस्य उपयोगं कृत्वा। छात्राः गतरविवासरे क्रीडाङ्गणे आसन्। बहु समीचीनं महोदय। बालकः 5 वादने क्रीडाङ्गणे आसीत्। भक्ताः प्रातःकाले मन्दिरे आसन्। बहु समीचीनं। युवकाः 10 वादने महाविद्यालये आसन्। किम् एतत् स्पष्टमस्ति वा? समस्या नास्ति। कृपया वदतु। महिलाः प्रातः काले मन्दिरे आसन्। बहु समीचीनं। कृपया। एषः युवकः अस्ति। अहम् अपि युवकः अस्मि। अहं युवकः अस्मि। अहं बालः आसम्। अहं शिक्षकः अस्मि। अहं छात्रः आसम्। अहं चिकित्सकः अस्मि। अहं रुग्णः आसम्।
अहं रुग्णः आसम्। किं स्पष्टमस्ति वा न? अहं प्रातःकाले 10 वादने विद्यालये आसम्। भवत्याः 10 वादने, भवती 10 वादने कुत्र आसीत्? अहं 10 वादने गृहे आसम्। भवान् 12 वादने कुत्र आसीत्? अहं 12 वादने सङ्गणकयन्त्रकक्षायाम् आसीत्। भवान् सोमवासरे कुत्र आसीत्? अहं सोमवासरे कार्यालये आसम्। कृपया। अहं सोमवासरे विवाहप्रसङ्गे आसम्। बहु समीचीनं। भवती प्रातःकाले 7 वादने कुत्र आसीत्? अहं प्रातःकाले 7 वादने मम गृहे आसीत्। भवन्तः सर्वे दूरदर्शनं पश्यन्ति वा न? दूरदर्शने एकः कार्यक्रमः आसीत्, राज पिछले जन्म का। तस्मिन् कार्यक्रमे जनाः पूर्वजन्मे गतवान् दृष्ट्वा ते सर्वे कः अभवत्। अहं पूर्वजन्मे नायकः आसम्। भवन्तः सर्वे पूर्वजन्मे कः आसन्? अहं पूर्वजन्मे गायिका आसम्। बहु समीचीनम्। अहं पूर्वजन्मे महानायकः आसम्। बहु समीचीनं। भवान्? अहं पूर्वजन्मे शिक्षक एव आसम्। बहु समीचीनं, बहु समीचीनं। कृपया। अहं जन्मे चटुलः आसम्। भगीरथ महोदय? अहं पूर्वजन्मे ब्रह्म आसम्। तर्हि अद्य जन्मे अपि ब्रह्म अस्ति। अद्य वचने का दरिद्रता। अहं निर्धनः आसम्। वयं सर्वे निर्धनाः आस्म। अहं पराधीनः आसम्। वयं सर्वे पराधीनाः आसम्। अहं मूर्खः आसम्। वयं सर्वे मूर्खः आस्म। किम् एतत् स्पष्टमस्ति वा न? अहम् एकमेकं वाक्यं वदामि, भवन्तः सर्वे बहुवचनं करोतु। अहं वानरः आसम्। वयं वानराः स्मः। अहं दुर्बलः आसम्। वयं दुर्बलाः आस्म। अहं नृपः आसम्। वयं नृपाः स्मः। बहु सत्यं। किम् एतत् स्पष्टमस्ति वा? कोऽपि समस्या अस्ति वा न? तर्हि कृपया एकवचनं वा बहुवचनं वाक्यं कृपया ददातु। आसम्, आस्म शब्दस्य प्रयोगं कृत्वा। अहं छात्रः अस्मि। आसम्। वयं सर्वे शिशवः आस्म। बहु समीचीनं। मृणाल महोदय? अहं बालः आसम्। वयं बालाः आस्म। अहं बालः आसम्। वयं बालाः आस्म। अहं चतुरः आसम्। चतुरा आसम्। वयं चतुराः आस्म। प्रियंका भगिनी कृपया। अहं पराधीना आस्म। आसम्। अहं पराधीना आसम्। वयं पराधीनाः
आस्म किम् एतत् स्पष्टमस्ति वा न कोऽपि समस्या